ओम श्री गुरुभ्यो नमः। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ सप्तषष्टितमं दशकं भगवतस्तिरोधानादिवर्णनम्। स्फुरत्परानन्दरसात्मकेन त्वया समासादितभोगलीलाः असीममानन्दभरं प्रपन्नाः महान्तमापुर्मदमम्बुजाक्ष्यः। निलीयते सौ महिमय्यमायं रमापतिर्विश्वमनोभिरामः इति स्म सर्वाः कलिताभिमानाः निरीक्ष्य गोविन्दतिरोहितो भूः। राधाभिधान्ता वदजातगर्वाम् अतिप्रियां गोपवधूं मुरारे भवानुपादाय गतो विदूरं तया सह स्वैरविहारकारी। तिरोहिते तत्त्वयि जाततापाः समं समेताः कमलायताक्ष्यः वने वने त्वां परिमार्गयन्त्यः विषादमापुर्भगवन्न पारम्। हा चूत हा चम्पककर्णिकार हा मल्लिके मालति बालवल्यः किं वीक्षितो नो हृदयैकचोरः इत्यादितास्त्वत्प्रवणा विलेपुः। निरीक्षितोऽयं सखि पङ्कजाक्षः पुरो ममेत्याकुलमालपन्ति त्वां भावना चक्षुषि वीक्ष्य काचित् तापं सखीनां द्विगुणीचकार। त्वदात्मिकास्ता यमुना तटान्ते तवानुचक्रुः किल चेष्टितानि विचित्य भूयोऽपि तथैव मानात् त्वया विमुक्तां ददृशुश्च राधाम्। ततः समन्तात् विपिने समान्तात् तमोऽवतारावधिमार्गयन्त्यः पुनर्विमिश्रा यमुना तटान्ते वृषौ विलेपुश्च जगुर्गुणांस्ते। तथा व्यथा सङ्कुलमानसानां व्रजाङ्गनानां करुणैकसिन्धो जगत्त्रयी मोहनमोहनात्मा त्वं पादुरासी रयिमन्दहासी। सन्दिग्धसन्दर्शनमात्मकान्तं त्वां वीक्ष्य तन्व्यः सहसा तदानीं किं किं न चक्रुः प्रमदाधिभारात् सत्वं गदात् पालय मारुतेश। नारायणाखिलगुरो भगवन् नमस्ते। नारायणाखिलगुरो भगवन्।